ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः होढः इति। तत्र हस्य ढः स्यात् झलिपदान्ते च इति तस्य अर्थः अस्माभिः दृष्टः। हल्याभ्यो दीर्घात् सुदिस्य कृतं सुदिस्य पृक्तं हल् इत्यनेन सोर्लोपः भवति। ततः पदान्तत्वात् हस्य ढः अर्थात् ढकारादेशः भवति। तस्य चर्त्वेन डकारः जष्ट्वेन डकारः लभ्यते, पुनः चर्त्वेन टकारः लभ्यते। नाम वैकल्पिकचर्त्वेन तत्र लिट् लिड् इति रूपद्वयं तत्र लब्धं भवति। एवञ्च लिहौ लिहः लिहं लिहौ लिहः लिह लिड्भ्याम् इत्यादीनि अन्यानि अपि रूपाणि तत्र अस्माभिः साधितानि। सप्तमी बहुवचने तावत् लिट्सु लिट्सु इति रूपे विशेषः प्रक्रियागतः कश्चन दृष्टः। धुडागमविकल्पपक्षे अत्र सर्वाणि अपि रूपाणि अस्माभिः दृष्टानि। नाम विकल्पेन रूपद्वयं यानि यद् अत्र भवति, यद् मूले च दत्तं वर्तते तद् दृष्टम् इति। लिह इति शब्दगतः विशेषः दृष्टः। अस्य शब्दस्य मूले अस्माभिः धातुः दृष्टः। तस्मात् धातोः क्विपि सति कृदन्तत्वेन प्रातिपदिकसंज्ञायाम् अत्र सर्वासु विभक्तिषु सर्वेषु च वचनेषु अस्माभिः रूपाणि दृष्टानि। ततः तत्र अग्रे दुह् इति धातुमादाय क्विपि सति दुह् इति हकारान्तः यः प्रातिपदिकः साधितः, यस्य च अग्रे धुग् धुग् इति रूपद्वयं प्रथमाविभक्तेः एकवचने अस्माभिः साधनीयं वर्तते। तन्निमित्तं तत्र दुह् इत्यस्य हकारस्य घकारादेशः भवतु, तदर्थम् अग्रे सूत्रम् आरब्धं वर्तते। साक्षात् होढः एतत् सूत्रसमनन्तरमेव इदं सूत्रम् अस्माभिः पठितं। दादेर्धातोर्घः इति तत्र सूत्रे किं किम् अनुवर्तते, कथं च अस्य सूत्रस्य अर्थः सम्पन्नः भवति, अर्थः च कः भवति इति अस्माभिः तत्र दृष्टम्। उपदेशे दादेर्धातोः नाम उपदेशावस्थायां यः दकारादिः धातुः वर्तते तस्य धातोः हस्य घः स्यात्, नाम तस्य हकारः यः वर्तते तस्य हकारस्य स्थाने घकारादेशः भवति। कदा झलिपदान्ते च अथवा झल् प्रत्याहारस्थः वर्णः परतः भवेत्, अथवा तत्र अयं हकारः पदस्य अन्ते स्यात् तदा समीचीनम्। अस्मिन्नेव क्रमे तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। तत्र उक्तं दादेरित्येतत्तु धातोः इत्यस्य सामानाधिकरण्येन अन्वेति। दः आदिः यस्य इति बहुव्रीहिः, नाम दादि इत्यस्य विग्रहोऽपि दर्शितः। धातोः इति द्वितीयं धातुग्रहणं तु धातोः उपदेशकालं लक्षयति। एवं खलु? नाम उपदेशकाले यः नाम उपदेशावस्थायां यः धातुः दकारादिः इति कथयति। ततश्च फलितमाह उपदेशे इत्यादिना सूत्रार्थः अस्माभिः दृष्टः एव। ततः उक्तं धातुपदेशकाले यः दकारादिः धातुः तदवयवस्य हस्य इति। एतावत्यः इमाः पङ्क्तयः अस्माभिः गतपाठस्य अन्ते च दृष्टाः। एतावान् भागः च प्रथमे पाठे अस्माभिः तत्र पठितः। तदधुना तत्र अग्रे अस्माभिः सर्तव्यं वर्तते, गन्तव्यं वर्तते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः एषः अधुना आरब्धः भवति। व्याख्यातारम् अनुसरामः। किं कथयति? आवृत्तधातुग्रहणलब्धोपदेशग्रहणस्य फलं पृच्छति इति।
नाम धातोः इति वारद्वयं पठितं खलु। तर्हि द्वितीयवारं यः धातोः इति पठितं तेन किम् अत्र लभ्यते नाम उपदेशावस्थायां यः धातुः वर्तते सः एव तत्र दादिः यदि अस्ति तर्हि नाम दादिः कीदृशः धातुः नाम दकारादिः कीदृशः धातुः यः मूलतः उपदेशावस्थायामेव दकारादिः भवति इति सः धातुः एव अत्र ग्राह्यः। तस्य धातोः एव तत्र हकारस्य घकारादेशः कर्तव्यः इति किमर्थम् उक्तम् प्रश्नः अस्ति। इति किमर्थं न तत् इदानीं पृच्छन् अस्ति इति किमर्थम् उक्तम् तदेव कथयति। उपदेशे किमिति एवं खलु नाम उपदेशे इति कुतः उच्यते कथयति। अधोगिति मूले उक्तं खलु उपदेशे किम् अधोग् इत्यत्र यथा स्यात्। दामलिहमात्मनः इच्छति दामलिह्यति ततः क्वपि दामलिट् अत्र मा भूत्। इदानीम् इत्यत्र यथा स्यात् आदौ अस्माभिः उपदेशे किम् अधोक् इत्यत्र यथा स्यात् एतावत्याः अस्याः पङ्क्तेः अभिप्रायः ज्ञातव्यः वर्तते। तदर्थं व्याख्या आश्रयणीया। व्याख्यानं दृष्ट्वा अत्र अभिप्रायः कः सः मनसि स्थापनीयः। पुनः मनसि तम् अभिप्रायं स्थापयित्वा वयं स्वसौकर्यानुसारम् अवश्यं तस्य प्रतिपादनम् अनुवादं च मनसि कुर्याम चिन्तनं कुर्याम येन सा पङ्क्तिः स्पष्टतां गच्छेत्। समीचीनं कथयति। उपदेशे किमिति अधोक् इति आम् तर्हि इदानीम् अधोक् इत्यत्र अस्ति विचारः। तर्हि अधोक् इति यद्रूपं वर्तते यत् क्रियापदम् इदं क्रियापदं भवति तस्य सिद्धिः कथं जायते इति एतद् आदौ द्रष्टव्यं। ततः अत्र एव नाम उपदेशे इति किं नाम धातोः इत्यस्य आवर्तनेन उपदेशे इति अर्थः यः लब्धः वर्तते सूत्रे सः अर्थः कुतः लभ्यते इति च द्रष्टव्यं वर्तते। किञ्च उपदेशः नाम कः इत्यपि वयं सुतरां जानीमः। को नाम उपदेशः इत्यस्य अर्थः अस्माभिः सुष्ठुतया ज्ञायते। यतोहि तत्र उपदेशे जनुनासिक इत्यत्र अस्माभिः उपदेश आद्योच्चारणम् इत्यत्र उपदेशस्य स्वरूपं विस्तरेण अस्माभिः ज्ञातं वर्तते। अस्तु आम् तर्हि कथयति अधोगिति रूपसिद्धिं कथयति। दुह प्रपूरणे लङ् धातुः कः दुह प्रपूरणे प्रपूरणार्थकः धातुः भवति दुह इति लङ् लकारः भवति। दुह लङ् अडागमः लुङ् लङ् लङ् षडुदात्तः इत्यनेन अडागमः भवति अदुः। समीचीनं। ततः कथयति तिप् शप् एवं खलु तस्य लुक् एवं खलु अदादि गणः आदादिकः अयं धातुः अतः अधिप्रभृतिभ्यः शपः इत्यनेन शपः लुक् भवति एवं खलु अदुह तिप् अदुहति अदुह अति यः अर्थात् शप् यः वर्तते तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति। तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। सम्यक् अदुहति इति लभ्यते। तदनन्तरं कथयति लघुपदगुणः अर्थात् दुह इत्यत्र यः उकारः वर्तते उपधावर्णः कः उकारः वर्तते तस्य गुणः भवति। अदोहति कथयति हल्ङ्यादिना तिपोलोपः हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रं पूर्वम् अस्माभिः पठितमेव वर्तते। तेन तिपः लोपः भवति। सम्यक्। ततः कथयति दादेः इति हस्य घः नाम दादेर्धातोर्घः इत्यनेन सूत्रेण अस्य हकारस्य स्थाने घकारः भवति। समीचीनं। का स्थितिः जायते धुग् नैव दुघ् नैव लघुपदगुणोऽपि जातः वर्तते किल। अतः दोघ् नैव तथा नास्ति खलु कुतः आगतः अन्ते ति इत्यस्य तु लोपः कृतः अतः यः कोऽपि नावशिष्टः अधुना। अतः कथम् अदोघ् इति खलु स्थितिः जाता।
कथयति एकाचो बशो बश् झषन्तस्य स्तुभोः इति सूत्रम् अस्माभिः अचिरेण पठिष्यते। अग्रे एव एकाचो बशो भष् झषन्तस्य स्थूः इति भष् भावेन दकारस्य धकारः। भष् भावः कः भवति इति सर्वम् अग्रे ज्ञास्यते। अत्र एवमेव चिन्तयन्तु, अदोघ् इत्यवस्थायां धातोः यः दकारः वर्तते तस्य दकारस्य स्थाने धकारः भवति। का स्थितिः लब्धा? अधोघ् इति स्थितिः लब्धा। अग्रे कथयति तत्र वावसाने इति चर्त्वजस्त्वे इति भावः। नाम वावसाने इत्यनेन पक्षे चर्त्वं भवति, पक्षे जष्त्वं भवति। चर्त्वं यत्र भवति तत्र अधोक् इति रूपं भवति, जष्त्वं यत्र भवति नाम तत्र घकारः यः वर्तते तस्य स्थाने गकारः आगच्छति, अतः पक्षे अधोग् इति रूपं भवति। नाम ककारान्तम् एकम् अत्र रूपं भवति, गकारान्तं च अत्र अपरं रूपं भवति इति। समीचीनं। कथयति तर्हि रूपसिद्धिः अस्माभिः सम्यक्तया ज्ञाता। यथा स्यादिति मूले उक्तं खलु। उपदेशे किम् अधोक् इत्यत्र यथा स्यात् नाम अधोग् इति प्रयोगे दादेर्धातोर्घः इत्यनेन घत्वं यथा स्यात् तदर्थम् उपदेशग्रहणं कृतं। कुतः का तत्र समस्या दकारस्य घकारादेशार्थम् इत्येतत् तत्र उच्यते। यथेति प्राप्तियोग्यतायां नाम यथा स्यात्, यथा इत्यत्र तत्र योग्यतार्थे नाम प्राप्तेः योग्यतार्थे इदम् अव्ययम् अत्र प्रयुक्तं वर्तते इति भावः। कथयति घत्वम् अत्र प्राप्तियोग्यं नाम यस्य प्राप्तिः प्राप्त्यै योग्यम् अत्र घत्वं वर्तते नाम घकारः अत्र दुह् इत्यस्य हकारस्य स्थाने भवेत् इति कथयति। तच्च उपदेशग्रहणे सत्येव स्यादित्यर्थः। नाम यदा तत्र सूत्रे उपदेशे दादेर्धातोः नाम उपदेशावस्थायां यः दकारादिः धातुः वर्तते तस्य एव हकारस्य घकारः वर्तते इति यावता नोच्येत तावता अत्र अस्य दुह् इत्यस्य अधोग् इत्यत्र दुह् इत्यस्य हकारस्य घकारः न स्यात्। कुतः कथयति घत्वप्रवृत्तिवेलायां दुह् धातोर्दकारादित्वं नास्ति। एवं खलु। यस्मिन् समये अस्माभिः अत्र घत्वस्य प्रवृत्तिः दर्शनीया वर्तते तत्समये दुह् धातोः तत्र दकारादित्वं नास्ति। नाम अयं यः धातुः वर्तते सः दकारादिः नास्ति। एवं खलु। कृते अडागमे तदागमास्तद्ग्रहणेन गृह्यन्ते। यदागमाः यद्ग्रहणेन नैव एवं यदागमन्यायः एव अस्ति, परन्तु व्याख्याता तदागम इति कथयति। तत्र वस्तुतः एषा परिभाषा यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इत्येवं रीत्या एषा परिभाषा प्रसिद्धतया श्रूयते। अस्माभिः पूर्वम् असकृत एषा व्याख्यादिषु चर्चिता वर्तते। नाम अडागमः क्रियते खलु लुङि परतः धातोः। एवं खलु कथयति। तर्हि नाम सः अट् टित्वात् यस्य उक्तः कस्य उक्तः दादेः धातुः उक्तः तस्य आद्यवयवत्वेन खलु तिष्ठति। एवं किल। अतः तत्र उच्यते तदागमास्तद्ग्रहणेन गृह्यन्ते इत्यकारादित्वात्। नाम तर्हि अट् यः आगमः कृतः यः च घत्वात् पूर्वमेव प्रवर्तते सः तस्य एव अवयवभूतः भवति। धातोः पृथक् न भवति सः। न केवलः अट् इति आगमः एव, परन्तु अन्येपि सर्वविधाः आगमाः तत्र इत्थमेव अस्माभिः प्रतिपाद्यन्ते। नाम यः योऽयमागमः यस्य उक्तः भवति सः आगमः तस्य उक्तस्य एव अवयवभूतः भवति, तस्मात् पृथक् न भवति। समीचीनं। कथयति इत्यकारादित्वात्। नाम तथा चेत् अयं धातुः अकारादिः सम्पद्यते भोः। एवं खलु। कथयति अतोऽत्र घत्वं न स्यादिति तत्र अव्याप्तिः स्यात्। नाम तर्हि अधुना एषः धातुः दकारादिः नास्ति। अङ्गीकुर्मः उपदेशावस्थायां तु एषः दकारादिः अस्ति, परन्तु अधुना
अटः आगमनानन्तरम् अयं धातुः अधुना तत्र अकारादिः सम्पन्नः वर्तते, न तु दकारादिः वर्तते। अतः घत्वं न स्यात्। घत्वं यदि न स्यात् तर्हि अदोः इति अनिष्टं रूपं किमपि स्यात्। एवं खलु? तदेव कथयति अतोऽत्र घत्वं न स्यात् इति अव्याप्तिः स्यात्। नाम अव्याप्तिदोषः अत्र, नाम लक्ष्यस्य लक्षणे अप्रवृत्तिः, अव्याप्तिः इत्युच्यते। सम्यक् कथयति उपदेशग्रहणे तु नायं दोषः। नाम उपदेशग्रहणं यदा क्रियते स च अर्थः धातोः इत्यस्य आवर्तनेन आगच्छति इति अस्माभिः पूर्वं पठितं, तदा तु अयं दोषो न भवति। कुतः कथयति घत्वप्रवृत्तिवेलायां नाम घत्वस्य यदा प्रवृत्तिः भवति तदा दुहेः अत्र दकारादित्वाभावे अपि धातूपदेशकाले दादित्वादिति भावः इति। नाम घत्वस्य प्रवृत्तिः यदा भवति अत्र अडागमानन्तरं तदा अङ्गीकुर्मः अयं धातुः तस्मिन् समये अकारादिः न तिष्ठति। तस्मिन् समये अयं धातुः क्षन्तव्यः, तस्मिन् समये अयं धातुः दकारादिः न तिष्ठति, परन्तु तस्मिन् समये अयं धातुः अकारादिः तिष्ठति। परन्तु तदा घत्वविधानाय नाम दुह् इत्यस्य यः हकारः वर्तते तस्य हकारस्य स्थाने घकारादेशाय अस्माभिः तत्र उपदेशावस्थायां द्रष्टव्यं यद् अयं धातुः कीदृशः। पश्चात् सः अडागमद्वारा वा कथञ्चित् वा प्रकारान्तरेण वा यत्किमप्यादित्वं प्राप्तवान् स्यात् सः धातुः, परन्तु उपदेशावस्थायां नाम मूलतः यद् सूत्रकारेण अथवा गणपाठकारेण अर्थात् ऋषिः पाणिनिः एव गणपाठकारेण उपदेशावस्थायां येन रूपेण सः धातुः उपदिष्टः तत्र निर्णयः कर्तव्यः। आम् दादित्वम् अस्ति चेत् तस्य घत्वमपि भवति। पश्चात् सः किमप्यादित्वं वा प्राप्नुयात्। तदेव अत्र उक्तवान्। घप्रवृत्तिवेलायां दुहेः अत्र दकारादित्वाभावे अपि धातूपदेशकाले दादित्वादिति भावः, अतः घत्वं भवत्येव। एवं खलु? कथयति तदेवम् अव्याप्तिपरिहारफलम् उक्त्वा अतिव्याप्तिपरिहारफलमाह नाम तत्र अव्याप्तिपरिहारफलं कथयित्वा किमस्ति अव्याप्तिपरिहारफलं नाम अव्याप्तेः परिहारार्थं फलं किम्? तत्फलम् अधोग इति वर्तते। अपि च अव्याप्तिः केन वार्यते? अव्याप्तिः प्रकृतसूत्रे धातोः इत्यस्य आवर्तनेन उपदेशार्थः यः स्वीक्रियते, नाम उपदेशे यः धातुः दादिः इत्येवम् अर्थः यः स्वीक्रियते तदर्थं पुरस्कृत्य अत्र एतादृशः अर्थः अथवा एतादृशः अव्याप्तिदोषः वारितः भवति इति भावः। समीचीनम्। अग्रे कथयति तदेवम् एवम् उक्त्वा कथयति अतिव्याप्तिपरिहारफलमाह। नाम इदानीं क्वचित् अतिव्याप्तिदोषः अपि जायमानः अस्ति। एवं खलु? नाम यदि उपदेशे इति ग्रहणं न कुर्मः तर्हि अतिव्याप्तिदोषोऽपि वर्तते। अव्याप्तिदोषस्तु अस्ति एव, अतिव्याप्तिदोषोऽपि वर्तते एव। तर्हि अतिव्याप्तिदोषः क्व इति चेत् तद् कथयति। नाम कदा एतद् दोषद्वयमपि कदा यदि उपदेशे इति ग्रहणं न क्रियेत तर्हि किमः दामेति मूले पश्यन्तु दामलिहमात्मन इच्छति दामलिह्यति ततः क्विपि दामलिट् अत्र मा भूत् इति पठनीयमस्ति अस्माभिः अधुना। अत्र अतिव्याप्तिः लक्षणस्य जायमाना अस्ति। तन्निवृत्त्यर्थम् उपदेशे दादेः इत्यत्र उपदेशग्रहणं यत् कृतं वर्तते तस्य प्रयोजनमपि अस्माकं स्फुटं भविष्यति। समीचीनं। कथयति आम् ग्रीवासु गवादिपशुबन्धनार्थरज्जुपर्यायः दामशब्दः।
अस्माकं पहाडीभाषायां उच्यते गळामा। अस्तु, परन्तु भवन्तः अत्रापि अवगच्छन्तु, एतत् सर्वत्र भवति। यत्रापि पशवः बध्यन्ते, तेषां बन्धनं यत्र क्वापि क्रियते तत्र एतादृश्याः रज्ज्वाः प्रयोगः क्रियते एव। कथयति ग्रीवासु गवादिपशुबन्धनार्थरज्जुपर्यायः नामशब्दः। तस्य नाम येन यया रज्ज्वा तेषां गवादीनां बन्धनं क्रियते, कण्ठे स्थाप्यते रज्जुः, सः तदर्थम् अयं दामशब्दः प्रयुज्यते इति भावः। एवं खलु? तर्हि कथयति लिह आस्वादने दामलेढीति दामलिट्। एवं खलु? लिह आस्वादने इति धातुः भवति, ततः दामलेढी शावकः भवति अथवा गौः भवति अथवा अजः भवति, अजशावकः भवति, महिषः भवति वा, तस्य अन्यत् किमपि कार्यं नास्ति चेत् सः एकं कार्यम् इदमेव कुर्वन् भवति। किं? तद्दाम्नः लेहनं, जिफया तस्य तत्र तद् लिहन् भवति सः। अतः तादृशः अयं किमस्ति, लिह नाम दामलेढी इति दामलिट्। नाम अत्र दाम इति उपपदे सति लिह आस्वादने इति धातोः क्विपि सति, नाम क्विप् इति प्रत्ययः क्रियते, ततः दामलिट् इति रूपं तत्र सिद्धं भवति। दाम इत्यत्र दामन् इति शब्दः भवति, तस्य नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति। समीचीनम्। अत्र दामलिट् इत्यत्र मूलतः शब्दः भवति दामलिह। एवं खलु? दामलिह इत्यस्य दामलिट् इति रूपस्य साधनाय भवतां क्लेशो न स्यात्, यतोहि होढः इति सूत्रपठनवेलायां लिट् लिड् इत्येवं रूपद्वयम् अस्माभिः तत्र पठितम्। अतः सम्यक् कथयति तम् आत्मनः इच्छति इत्यर्थे, नाम दामलिट् यः वर्तते तं दामलिहम् आत्मनः इच्छति। शकुन्तला वा, गृहिणी वा, माता वा, कृषकः वा, गृहस्थी वा, यः कोऽपि, मम गृहे अपि एकः दामलिट् भवेत्। गृहस्य शोभा भवति गौः। कथयति तम् आत्मनः इच्छति इत्यर्थे स्व आत्मनः क्यच् इति क्यचि, नाम दामलिह्, दामलिट् इत्यत्र मूलशब्दः कः? दामलिह् इति द्वितीयान्तात् क्यच् प्रत्ययः भवति। समीचीनं। तर्हि दामलिह् क्यच्, क्यचः तत्र य अवशिष्यते, दामलिह् य इत्यस्य, नाम क्यचः य इति अवशिष्यते, दामलिह् य, दामलिह्य इति एतावत् यद् लब्धम् अस्माकं, तत्र कथयति सनाद्यन्ताः इति धातुत्वात्। सनादिप्रकरणे अस्माभिः तत्र नामधातूनां विषये पठिष्यते। नामधातुविषये एव एषा चर्चा वर्तते। कुमारीः इच्छन् इत्यादिषु पूर्वम् अस्माभिः एतादृशी व्यवस्था दृष्टा तत्रापि। अस्तु, कथयति सनाद्यन्ताधातवः इति धातुत्वात्, नाम धातुसंज्ञा तस्य भवति इति कृत्वा, तर्हि दामलिह्य इति धातुः नामधातुः सम्पन्नः अस्ति अधुना अस्माकं पुरतः। सम्यक्। धातुत्वात् तिपिशपि, नाम तिपि प्रत्यये परतः शपि तिप् भवति, मध्ये शप आगच्छति। किं? दामलिह्यति इति रूपं, दामलिह्यति इति क्रियापदं तत्र सिद्धं भवति। सम्यक्। तर्हि अत्र स्मरन्तु, अत्र कथम् अस्माभिः प्रक्रियायां रूपसिद्धिः कृता। कथयति ततः क्विपीति, अर्थात् ततः नाम कुतः? मूले उक्तं खलु ततः क्विप्, नाम ततः नाम कुतः? कथयति क्यजन्तात् कर्तरि क्विपि, नाम क्यजन्तः यः शब्दः सः कः? दामलिह्य इति खलु क्यजन्तः शब्दः। ततः कर्तरि क्विप्, नाम कर्तरर्थे क्विप् प्रत्ययः विधीयते। एवं खलु? अल्लोपे यलोपे च, एवं किल? नाम क्विपः तत्र दामलिह्य इति अस्ति खलु, दामलिह्य इत्यत्र यकारोत्तरवर्ती यः अकारः तस्य लोपः क्रियते, दामलिह्य इति अवशिष्यते।
यलोपे तत्र यकारः यः वर्तते तस्य यकारस्यापि तत्र लोपः भवति वा न वा? लोपोयोर्वलि इत्येव किल? अस्तु, लोपः जातः चेत् किम् अवशिष्टं? तत्र दाम लीह् इत्येव खलु तत्र शब्दः अवशिष्टः। लोपोयोर्वलि इत्यनेन न भवति। यस्य लोपः इति एकं सूत्रमग्रे पठिष्यते तेन भवति। अतः यकारस्य लोपः भवति। कः शब्दः अवशिष्टः? दामलिह इति शब्दः अवशिष्टः। कथयति अग्रे, दामलिह शब्दात् सोर्लोपे, नाम तत्र सुप्रत्ययः भवति प्रथमाविभक्तेः एकवचने, होढः इति ढत्वे, नाम दामलिह इत्यत्र यः हकारः वर्तते तस्य हकारस्य स्थाने ढकारः भवति। होढः इति सूत्रं यदस्माभिः अस्मिन् प्रकरणे आरम्भे एव पठितम् इति ढत्वे वावसाने इति चर्त्वविकल्पे दामलिट्, वावसाने इत्यनेन सूत्रेण चर्त्वस्य विकल्पः भवति, अतः दामलिट् इति रूपं सिद्धं भवति। तर्हि पश्यन्तु, दामलिट् इति पूर्वमपि साधितम् अस्माभिः रूपं, परन्तु तत्र अर्थः भिन्नः वा न वा? दामलेढि इति दामलिट्, दामलिह्य तत्र दामलिहम् इच्छति यः सः तत्र सोऽपि तत्र दामलिट् इति भवति इति। अतः एव तत्र उक्तं दामलिहम् आत्मनः इच्छति इति, दामलिह्यति। तत्र दामलिह्यति इति कुतः उक्तं? नाम अत्र सनादि, नाम अत्र सत्यं सनादिधातुः यः क्यजन्तः धातुः सम्पन्नः वर्तते, क्यच सनादिषु अन्तर्भवति इति कृत्वा क्यजन्तः धातुः यः सम्पन्नः वर्तते तस्मात् अत्र क्विपि सति दामलिट् इति रूपं सिद्धं भवति इति। ततः अग्रे किं कथयति व्याख्याता? अत्र मा भूदिति मूले उक्तम्, अत्र मा भूत् इत्युच्यते। कथयति? माङि लुङ् नाम मा भूत् इत्यत्र वस्तुतः तत्र भूत् इति क्रियापदं वर्तते। किं? वस्तुतः अभूत् इति लुङः क्रियापदं तत्, परन्तु माङि सति अडागमः न भवति। तत्र च उच्यते सर्वलकारापवादः, नाम लुङ्लकारः अस्ति इति कृत्वा तत्र तन्नाम भूतकालस्य एव अर्थः ग्राह्यः इति न भवति। एषः नाम माङः योगे यः लुङ्लकारः प्रयुज्यते सः सर्वलकारापवादः भवति। नाम सर्वेषां लकाराणां सर्वान् लकारान् प्रबाध्य प्रवर्तते। नाम अन्येषां लकाराणां ये अर्थाः भवन्ति तेषाम् अर्थाः अपि अत्र भवन्ति। मा भूत् कोऽर्थः? अर्थात् न भवेत् इति अर्थः भवति। एषा व्यवस्था अस्य विषये वर्तते, तद् वयं विस्तरेण इतोपि अग्रे दशगण्याम् अर्थात् तिङन्ताधिकारे किञ्च तत्र अग्रे क्व लकारार्थप्रकरणे इतोपि वयं लकारार्थप्रपञ्चं विस्तरेण पठिष्यामः। समीचीनम्। कथयति? अत्र घत्वं न भवेत्, नाम दामलिह इति अत्र यः नाम धातुः अत्र कः आसीत्? दामलिह्य इति खलु धातुः अत्र आसीत् क्यजन्तः, सोऽपि दकारादिः एव वर्तते वा न वा? दादेर्धातोर्घः इत्यत्र दादेः इत्युक्तं खलु, नाम दकारादिः धातुः अपेक्षितः। अतः अत्रापि दामलिह्य इत्यपि दकारादिः एव धातुः वर्तते। तर्हि अत्रापि दामलिह इत्यत्रापि तत्र घत्वं स्यात् वा न वा? घत्वं यदि स्यात् तर्हि तदेव यथा अधोग इत्यत्र अन्ते गकारः श्रूयते तद्वद् अत्रापि दाम लिग् इति अनिष्टं रूपं भवति स्म। रूपं किमपेक्षितं? रूपं तु तत्र ढत्वानन्तरं यत् टकारान्तं डकारान्तं वा रूपद्वयं लभ्यते तदेव अपेक्षितं। दाम लिट् दाम लिड् वा, सम्यक् तदेव व्याख्यातः कथयति। अत्र घत्वं न भवेत् इत्येतदर्थम्, एवं खलु? इत्येतदर्थम् अपि उपदेशग्रहणं, नाम घत्वं न भवेत् एतदर्थमपि अत्र उपदेशस्य ग्रहणं कृतं वर्तते इति भावः।
ततः कृते तु तस्मिन्, नाम यदा वयम् उपदेशग्रहणं कुर्मः तस्मिन् घत्वम् अत्र न भवति, नाम तदा तु घत्वं न भवति। कुतः? धातूपदेशे, नाम धातूनाम् उपदेशः यत्र ऋषिणा पाणिनिना कृतः वर्तते, तत्र दामलिह इति सुब्धातोः पाठाभावात् इति भावः। तत्र दामलिह इति सुबधातुः उपदेशावस्थायां न क्वापि दृश्यते। स्यात् नाम दामलिह्य इति धातुः क्यजन्तः दादिः, परन्तु धातुपाठे अर्थात् उपदेशावस्थायां यत्र मूलधातवः पठिताः वर्तन्ते तत्र एतादृशः यः कोऽपि धातुः नैव दृश्यते। अतः अयं तत्र उपदेशावस्थायां दादिः अयं धातुः न भवति इति कृत्वा अत्र अस्य दादेर्धातोर्घः इत्यस्य प्रवृत्तिः न भवति इति भावः। समीचीनम् इति एवं रीत्या एकेन उपदेशग्रहणेन पश्यन्तु, व्याप्तिदोषः अपि वार्यते, अतिव्याप्तिदोषः अपि वार्यते। तदिदं सर्वमपि विद्वद्भिः अथवा भाष्यादिग्रन्थेषु अथवा अभियुक्तैः धातोः इत्यस्य आवर्तनेन उपदेशे इति योऽयम् अर्थः लभ्यते, तस्मात् एवं रीत्या उभयत्रापि तत्र मर्यादा तिष्ठति, अनिष्टं रूपं न लभ्यते। तदिदं सर्वमपि अतीव सूक्ष्मचिन्तनपूर्वकम् अस्माकं तत्र पूर्वजाः व्याकरणविद्या प्रणेतारः ऋषेः अभिप्रायम् इतोपि सरलीकृत्य अस्माकं कृते प्रदत्तवन्तः सन्ति। समीचीनम्। अस्तु, अग्रे इदानीं वस्तुतः अस्माकं लक्ष्यं तु अन्यदेव अस्ति। अस्माकं लक्ष्यं तु अस्ति तत्र धुक् धुग् इति रूपद्वयं साधनीयं। यथा अधोग अधोक्, तत्र अन्ते गकारः अथवा ककारः कदा आगच्छति? अधोक् इत्यत्र कथं दृष्टम् अस्माभिः? यदा दादेर्धातोर्घः इत्यनेन घत्वं भवति। तद्वदेव अस्माभिः दुह् धातुः गृहीतः वर्तते, दकारादिः, तस्य अग्रे गत्वा धुक् धुग् इति रूपद्वयं साधयिष्यते। तद् मूलतः प्रथमाविभक्तेः एकवचने यद्रूपं वर्तते तद्रूपमेव दृष्ट्वा वयम् अनुमातुं शक्नुमः। किमिति चेत् तत्र तु नाम निष्पन्ने रूपे तु धकारः श्रूयते, अर्थात् धुक् धुग् एवं रीत्या, परन्तु धातुः यः स्वीकृतः वर्तते सः तु धातुः कीदृशः? दकारादिः वर्तते। अतः धातुः अयं दकारादिः यः धातुः तस्य दकारस्य धकारः कुतः आगच्छति, कथम् आगच्छति इति विवेचनम् अग्रे अस्माभिः पठनीयं वर्तते अधुना। समीचीनं। तदेव तत्रैव व्याख्याता कथयन् अस्ति, तथा च प्रकृतोदाहरणे सौ, अर्थात् यदुदाहरणम् अस्माभिः आरब्धं वर्तते दुह् इत्यस्मात् सुप्रत्यये परतः, प्रकृतोदाहरणे सौ अर्थात् सुप्रत्यये परतः दुघ् इति स्थिते, नाम दादेर्धातोर्घः इत्यनेन सूत्रेण हकारस्य स्थाने घकारादेशः भवति। सम्यक्। दुघ् इति स्थिते एकाचो नाम सत्यं, तत्र सूत्रमिदानीम् अग्रे आरभ्यते, तत् सूत्रं द्रष्टव्यमस्ति। एकाचो बशो भष्झषन्तस्य स्धोः इत्यस्ति। तत्र एतेन एव सूत्रेण अस्माभिः तत्र दुघ् सु इत्यवस्थायां दुघ् इत्यत्र यः दकारः वर्तते तस्य दकारस्य स्थाने धकारः करिष्यते। परन्तु इति तु एतावान् विषयः तु सरलः। आम्, एतेन सूत्रेण दकारस्य धकारः भविष्यति, धुक् धुग् इति रूपद्वयं तत्र सिद्धं भविष्यति इति कथने तु नास्ति क्लेशः।
परन्तु इदं सूत्रम् अधुना अत्र दलप्रयोजनपूर्वकम् अर्थात् पदप्रयोजनपूर्वकम् अस्माभिः पठनीयं वर्तते। समीचीनं। तत्र सूत्रमुच्यते। आं सूत्रं पठितमेव मया। एकाचो बशो भष् झषन्तस्य स्थुवोः इति। अस्तु। आम्, आदौ इदं जानीमः यत् कति पदानि अत्र वर्तन्ते, कस्यां कस्यां च विभक्तौ तिष्ठन्ति तानि इति। सूत्रे प्रथमं वर्तते एकाचः, षष्ठ्यन्तमिदं पदं वर्तते। कीदृशी षष्ठी अत्र भवति? स्थाने षष्ठीयोगा इति वा अथवा काचित् भिन्ना एव षष्ठी अत्र वर्तते वा इत्येतस्मिन् विषये अग्रे कथयिष्यते, व्याख्याता कथयिष्यति। द्वितीयं पदं भवति बशः। सम्यक्। षष्ठ्यन्तम् इदं पदं भवति, नाम षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति बशः। तदनन्तरं भष् इति प्रथमान्तं पदं भवति, तृतीयं पदं। चतुर्थं पदं झषन्तस्य इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं पदं भवति। स्ध्वोः इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः तत्र द्विवचनान्तं पदम् इदं भवति। अत्र विद्यमानानां पदानां विग्रहः द्रष्टव्यः वर्तते। तत्र एतेषां विग्रहविषये चर्चा करिष्यते, व्याख्याता अपि करिष्यते, वयमपि करिष्यामः। वयं तद् व्याख्यातारम् अनुसरन्तः एव करिष्यामः। यतोहि एकाचः झषन्तस्य स्ध्वोः इति पदत्रये अत्र विग्रहः द्रष्टव्यः वर्तते। तत्र अन्तिमं यत् पदं वर्तते स्ध्वोः, तस्य विग्रहः आदौ उच्यमानः वर्तते। किं? स च ध्वच स्ध्वौ इत्यस्ति उच्यमानं। स च ध्वच स्ध्वौ, तयोः स्ध्वोः, एवं किल? अत्र सप्तमीविभक्तेः द्विवचनमस्ति इत्युक्तमेव। नाम सकारः स इति व्यञ्जनं, ध्व इति च। स इति सुप्रत्यये परतः लभ्यते एव, स इति। अपि च ध्वम् अर्थात् तदेव, नाम त आतां झ, थ आथां, थास् आथां ध्वम् इड्वहिमहि। तत्र मध्यमपुरुषस्य बहुवचने यः प्रत्ययः पठ्यते तिङन्तेषु, तस्य ध्वमः अत्र ग्रहणं कृतं वर्तते इति भावः। समीचीनम्। अग्रे कथयति बशः इति स्थानषष्ठी इति। नाम बशः इति यत् पदं वर्तते सूत्रे, तत्र षष्ठी कीदृशी? स्थानषष्ठी वर्तते, एवं खलु? नाम अवयवषष्ठी नास्ति, सा स्थानषष्ठी भवति। नाम भषः स्थाने इत्यर्थः, एवं खलु? ततः तत्र एकाचः इति अवयवषष्ठी, एकाचः इत्यत्र अवयवषष्ठी अस्ति। कथयति एकः अच् यस्य अथवा एकः अच् यस्मिन् इत्यपि वक्तुं शक्नुमः। उभयतः अपि अत्र बहुव्रीहिः प्रतिपादयितुं शक्यते। परन्तु बहुव्रीहावपि नाम बहुव्रीहेः अपि या षष्ठी अत्र विहिता वर्तते, सा षष्ठी प्रकृते अवयवषष्ठी वर्तते, एवं खलु? ततः कथयति झषन्तस्य इति शब्दस्य इति विशेष्यं, झषन्तस्य इत्यस्य शब्दस्य इति विशेषणं। नाम एकाचः इति यद् अवयवषष्ठ्यन्तत्वेन प्रयुज्यते खलु, एकाचः इति, तद् झषन्तस्य इति शब्दस्य, झषन्तस्य इत्यस्य शब्दस्य इति विशेषणं। नाम
एकाचः झषन्तस्य इत्यस्य विशेषणं भवति इति भावः इति व्याख्याता अत्र कथयितुम् इच्छति। सम्यक् अग्रे कथयति एकाचकस्य झषन्तशब्दस्य अवयवः यः बश् तस्य भष् स्याद् इत्यन्वयः इति। एतावता पूर्णतया सूत्रार्थः न उक्तः, अन्वयं बोधयन्नस्ति। नाम कथं मिथः पदेषु सम्बन्धः वर्तते। नाम एकाचकस्य झषन्तशब्दस्य नाम तादृशः शब्दः यत् झषन्तः वर्तते, झष् वर्णान्तः वर्तते अथवा झष् झष् प्रत्याहारस्थवर्णान्तः यः वर्तते कः एकाच। एकाचकस्य झषन्तशब्दस्य अवयवः यः बश् नाम तस्य यः अवयवः बश् सः पूर्वं भवतु मध्ये भवतु अन्ते भवतु, अन्ते तु न सम्भवति, पूर्वं भवतु वा मध्ये भवतु वा यः क्वापि भवतु, तर्हि अवयवः यः बश् तस्य भष् स्यादित्यन्वयः। तस्य स्थाने भष् इति प्रत्याहारस्थः वर्णः भवति इति। बश् प्रत्याहारे ब ग ड द एते चत्वारः वर्णाः भवन्ति। भष् प्रत्याहारे भ घ ढ ध एवं खलु, एते च चत्वारः वर्णाः भवन्ति। एवं खलु, भ घ ढ ध सम्यक् इत्यन्वयः। ततः कथयति दादेर्धातोः नाम इत्यतः धातोः इति अवयवषष्ठ्यन्तम् अनुवर्तते, ततः धातोः इत्यस्य अनुवर्तनं भवति। कथयति तच्च झषन्तशब्देन अन्वेति, तस्य सम्बन्धः क्व झषन्तशब्देन। पदस्य इति अधिकृतं, पदस्य अधिकारः तु अस्ति एव। स्कोः संयोगाद्योरन्ते च इत्यतः अन्ते च इत्यनुवर्तते। अस्मात् सूत्रात् अन्ते च इत्यस्य अनुवर्तनं भवति इति भावः। एवं किल। तदाह धातोरवयव इत्यादिना सूत्रार्थः द्रष्टव्यः। नाम एतावता तु एषा एव चर्चा कृता, कस्य पदस्य क्व अन्वयः वर्तते, किं पदं केन सम्बध्यते, कस्मिन् समस्तपदे कः विग्रहः वर्तते इत्यादिकम्। अग्रे सूत्रार्थः उच्यमानः वर्तते किं धातोरवयव इत्यादिना। मूले पश्यन्तु किं कथयति धातोः अवयवः यः एकाच्। अत्र सूत्रार्थे प्रवेशादपि पूर्वं मया किञ्चित् वक्तुम् इष्यते। भवन्तः इदानीम् अत्रैव स्थित्वा किञ्चित् स्पष्टता ये यत्र शृण्वन्तु, अन्यथा अग्रे सूत्रार्थः अवगतः न भवति। चिन्तयन्तु, अत्र दुह् इति धातुः वर्तते, तस्य कति अवयवाः सम्भवन्ति भवन्तः वदेयुः। तत्र द इति एकः अवयवः वर्तते, उ इति द्वितीयः अवयवः वर्तते अथवा अन्यः अवयवः वर्तते, ह इति अन्यः अवयवः वर्तते। परन्तु प्रकृते किम् उच्यमानं वर्तते? नाम धातोः अवयवः कीदृशः अपेक्षितः? एकाच्। एकः अच् यस्य, एकः अच् यस्मिन्, एवं खलु इति खलु विग्रहः अत्र कृतः। अर्थात् धातोः तस्मिन् अवयवे न्यूनातिन्यूनम् अथवा अवरतः एकः अच् स्यात्। अतः अत्र धातोः अवयवः यः अस्माभिः स्वीकरिष्यते तत्र एकं व्यञ्जनम् एकः च स्वरः अपेक्षितः। समीचीनं। तर्हि दुह् इत्यत्र अवयवद्वयं सम्पद्यते। कथं भवन्तः वदेयुः? कथं? द उ दु
इति एकः अवयवः सम्पद्यते। कुतः? यतोहि अस्मिन् अवयवे एकः अच् अस्ति, ततः तस्य विग्रहः अपि अस्माभिः एकः अच् यस्मिन् अथवा एकः अच् यस्य एवं रीत्या विग्रहः कृतः वर्तते। यदि तु एकः एव अच् विवक्षणीयः तर्हि तु बहुव्रीहेः अपेक्षा नास्ति, तर्हि तु तत्र कर्मधारयः एव कर्तव्यः अथवा षष्ठी तत्पुरुषः वा तत्र कर्तव्यः। नाम धातोः यः अच् तावदेव, एकाच् इत्यादिकं न वक्तव्यम्, अथवा एकश्चासौ अच् इत्येव वक्तव्यं वा न वा। परन्तु धातोः अवयवः एकाच् उक्तः, एकाच् इत्यत्र च अस्माभिः बहुव्रीहिः आश्रितः वर्तते इति वयं जानीमः। समीचीनं। तर्हि प्रकृते अत्र अवयवद्वयं सम्पद्यते। दुः इत्यत्र द उ दु, अपि च उ ह उः इति। एवमेव उदाहरणार्थं भवतां कृते अहम् एकं शब्दं ददामि। पचत् तकारान्तशब्दः। अत्र कति अवयवाः सन्ति? कति एकाचः अवयवाः वर्तन्ते इति चेत् प इति एकः अवयवः वर्तते। पकार अकारे, यतः तत्र तस्मिन् अवयवे अकारः वर्तते। च चकार अकारः वर्तते। ततः अनन्तरं पकारोत्तरवर्ती यः अकारः वर्तते, ततः च यः चकारः वर्तते, तयोः अपि एकः समुदायः अथवा एकः अवयवः सः अपि भवितुमर्हति। कथम्? अच्। सम्यक्। तदनन्तरम् अत्, अन्ते अत् इत्यपि एकाच् अवयवः भवितुम् अर्हति। सम्यक्। एवमेव अत्रापि अवयवद्वयं भवति। दुः इत्यत्र उः इति एकः वर्तते, क्षन्तव्यं दु इति एकः वर्तते, उः इति च अपरः अवयवः अत्र वर्तते। अत्र किं कथयति पश्यन्तु। सूत्रार्थं वयं पश्यन्तः स्मः, पुनः तत्र गच्छामः। धातोः अवयवः यः एकाच्, धातोः अवयवभूतः यः एकाच्, झषन्तः सः अवयवः, एकाच् अवयवः किमन्तः अपेक्षितः? झषन्तः अपेक्षितः वा न वा। तर्हि तत्र धातोः अवयवः यः, तत्र अवयवद्वयं वर्तते। यः कोऽपि झषन्तः अवयवः ग्राह्यः वा न वा। तत्र धातोः एकाच् अवयवः दु इति तादृशः वर्तते, यस्य अन्ते तत्र झष् प्रत्याहारस्थः वर्णः भवति। एवं खलु। हकारः तु झष् प्रत्याहारे न भवति, परन्तु घत्वानन्तरम् इदं चिन्त्यमानं वर्तते। अर्थात् दादेर्धातोर्घः इत्यनेन सूत्रेण तत्र घत्वं जातं वर्तते खलु। एवं खलु। यतः घत्वविधायकं शास्त्रं तु अस्य दृष्टौ सिद्धम् अस्ति। कस्य? एकाचो वशो भष् इत्यस्य। यतोहि अष्टमाध्यायस्य द्वितीयपादस्य द्वात्रिंशं सूत्रं भवति। दादेर्धातोर्घः इदं तु एकाचो वशो भष् झषन्तस्य दुहोः इति तु तस्मिन्नेव पादे 37 सूत्रं भवति। एवं खलु। कथयति। आम्, धातोः मूले एव पश्यन्तः भवन्तु। धातोः अवयवः यः एकाच्, झषन्तः, तस्य अन्ते झष् अपि स्यात् अस्माकं सविधे, दुघ् इति स्थितिः लब्धः वर्तते। तदवयवस्य वशः दुघ् इति झषन्तः एकाच् अस्ति खलु। धातोः अवयवः एकाच् वर्तते, सः झषन्तः अस्ति खलु। तत्र कथयति तदवयवस्य, नाम तस्य अवयवभूतः यः बष् प्रत्याहारस्थः वर्णः वर्तते। एवं खलु। तत्र दु इति अवयवे यः एकाच् अवयवः वर्तते, तस्य अवयवस्य तत्र नाम तस्मिन् बष् प्रत्याहारस्थः कश्चन वर्णः वर्तते वा इति चेत् अस्ति। कः? दकारः।
ब ग ड द एते वर्णाः बश् प्रत्याहारे अन्तर्भवन्ति, अतः तत्र दकारः वर्तते, वा न वा? अतः कथयति बशः स्थाने भष् स्यात्, तस्य स्थाने भष् भावः वर्तते। इदानीं पश्यन्तु, बश् प्रत्याहारे कति वर्णाः वर्तन्ते? 4 इति उक्तं खलु। ब ग ड द। भष् प्रत्याहारे कति वर्णाः सन्ति? जभञ् अर्थात् भ घ ढ ध। एवं खलु, भ घ ढ ध। तर्हि अस्माकं सविधे दकारः कस्मिन् स्थाने वर्तते? ब ग ड द दुह इत्यत्र दकारः वर्तते खलु। ब ग ड द तु चतुर्थे स्थाने वर्तते। भषि चतुर्थः वर्णः कः अस्ति? भ घ ढ ध। चतुर्थः वर्णः धकारः वर्तते। अतः यथासङ्ख्यमनुदेशसमानम् इति नियमं पुरस्कृत्य अस्य दकारस्य स्थाने धकारः वर्णः आगच्छति। यद्यपि स्थानसाम्यमपि अस्ति, प्रयत्नसाम्यं तु नापि स्यात्, परन्तु यथासङ्ख्यनियमवशात् तस्य स्थाने धकारः तु प्राप्नोति एव खलु। एवं खलु। किम् उक्तं तत्र? निमित्तानि कानि उक्तानि? स्थाने भष् स्यात्, नाम बशः स्थाने भष् स्यात्, सकारे ध्वशब्दे पदान्ते च। पदान्ते इत्यस्यापि तत्र अनुवर्तनं भवति, यतः पदस्य इति अधिकारः अस्ति इत्युक्तमेव। अतः तत्र नाम बशः स्थाने भषादेशः भवति सकारे, नाम सकारः यदा परतः भवति तदा ध्वशब्दे पदान्ते च। ध्व इति शब्दः च यदा परतः भवति अथवा पदान्ते यदा इदं सर्वमपि लभ्यते तदा। समीचीनं। ततः तत्र इदं रूपं सिद्धं भवति। न साधनीयं तु अधुना अस्ति, नाम दकारस्य धकारः जातः, ततः धुग् इति स्थितिः लभ्यते। तदनन्तरम् अत्र तदेव जष्त्वं वैकल्पिकं च चर्त्वं करिष्यते। धुक् धुग् इति रूपद्वयं तत्र अस्माकं सविधे उपलब्धं भविष्यति, वा न वा? परन्तु ततः पूर्वं बष्भावविधायकस्य अस्य सूत्रस्य इतोपि सूक्ष्मतया केचन विचाराः कर्तव्याः वर्तन्ते। अत्र दलप्रयोजनम् अथवा सिद्धान्तः अत्र द्रष्टव्यः वर्तते। पूर्वपक्षिणः बहवः आक्षेपाः अत्र सम्मुखीकर्तव्याः वर्तन्ते। बहवः तु न सन्ति, केचन द्वित्राः अथवा एको वा स्यात्। पश्यामः। सूत्रार्थः दृष्टः। कथयति ननु सम्भवति सामानाधिकरण्ये वैयधिकरण्याश्रयणस्य अन्याय्यत्वात् एकाच झषन्तः यः धातुः तदवयवस्य बशः इत्येव अन्वयः उचितः, वा न वा? तत्र सामानाधिकरण्यं सम्भवत्येव खलु। क्व तत्र उक्तं खलु बशो भष् झषन्तस्य, नाम सूत्रार्थः कथमुक्तः? धातोः अवयवः एकाचः, नाम एकाचयः झषन्तः तदवयवस्य बशः स्थाने इत्युक्तं खलु। एकाचयः झषन्तः इत्युक्तं किल। नाम तत्र सामानाधिकरण्यं कयोः वर्तते इति आदौ अत्र द्रष्टव्यं। धातोः इति यद् अनुवृत्त्या लभ्यते तद् एकाचः इति च प्रकृते एव सूत्रे वर्तते। तद् अनयोः षष्ठीविभक्तिः समाना। लब्धः यः धातोः लब्धं यद्धातोः इति पदम् एकाचः इति चेत् पदं वर्तते, अनयोः षष्ठीविभक्तिः समाना। तथापि प्रकृते
नाम समानायां विभक्तौ सत्यपि प्रकृते अर्थभेदेन षष्ठी गृह्यते। नाम तत्र कथयति, पुनः पश्यन्तु, ननु सम्भवति सामानाधिकरणे, नाम धातोः एकाचः, नाम तादृशः धातुः यः एकाच् अस्ति, एकः अच् यस्मिन्, एवं रीत्या सामानाधिकरण्यं पुरस्कृत्य कथं न अत्र अस्माभिः अन्वयः क्रियते, सम्बन्धं क्रियते, परन्तु सूत्रार्थः तथा न कृतः वर्तते। सूत्रार्थः तु भिन्नः एव कृतः वर्तते। नाम एकाचः धातोः इति सूत्रार्थः न कृतः। सूत्रार्थः कथं कृतः पश्यन्तु, धातोः अवयवः यः एकाच् झषन्तः, तदवयवस्य बशः स्थाने झष् स्यात्, एवं रीत्या सूत्रार्थः कृतः वर्तते। न तु यः एकाच् धातुः वर्तते झषन्तः, एकाच् धातुः वर्तते झषन्तः तदवयवस्य इति नोक्तं वर्तते। अतः तत्रैव आक्षेपः क्रियमाणः वर्तते। किं ननु सम्भवति सामानाधिकरणे वैयधिकरण्याश्रयणस्य अन्याय्यत्वात्, नाम यदि सामानाधिकरण्यमस्ति एव खलु, तर्हि वैयधिकरण्याश्रयः कुतः ग्राह्यः? एवं खलु, सामानाधिकरण्यं नाम एकपदार्थवृत्तित्वं, वैयधिकरण्यं नाम असमानपदार्थवृत्तित्वं। नाम उभाभ्यां कस्यचित् एकस्यैव अर्थस्य प्रकटनं जायमानं भवति, काभ्याञ्चित् पदाभ्याम् अथवा शब्दाभ्यां, तयोः सामानाधिकरण्यत्वम् इत्युच्यते। सामान्येन तत्र समानाविभक्तिः यत्र दृश्यते तत्र कथयामः सामानाधिकरण्यत्वम् अस्ति इति कथयामः, परन्तु सर्वथा तथा न। तदस्मिन् विषये वयम् अग्रे समासेषु अपि द्रक्ष्यामः। पूर्वकालिकसर्वजरदपुराणनवकेवलाः समानाधिकरणेन, एवं खलु। तत्र समानाधिकरणविषये, नाम अथवा समासेषु समानाधिकरणविषये इतोपि अस्माभिः ज्ञास्यते। प्रकृते तु अत्र नाम एकाचः धातुः यः, एकाच् धातुः यः वर्तते तस्मात् धातोः इत्येव अर्थः कुतः न क्रियते। धातोः अवयवः यः एकाच् झषन्तः, तदवयवस्य बशः स्थाने भष् स्यात्, सकारे ध्वशब्दे पदान्ते च, एवं रीत्या अर्थः कुतः क्रियमाणः वर्तते। एवं खलु। तर्हि सामानाधिकरणे, नाम अत्र सामानाधिकरण्यस्य सम्भवः अस्ति एव खलु, समाना एव विभक्तिः वर्तते। तर्हि समाना विभक्तौ सत्यामपि तत्र एकत्र, नाम तत्र अवयवषष्ठ्याः आश्रयणेन किमर्थम् उभयोः शब्दयोः अन्यत्र अन्यत्र अन्वयः अथवा सम्बन्धः उच्यमानः वर्तते इति आक्षेपः। वैयधिकरण्याश्रयणस्य अन्याय्यत्वात्, एकाचः झषन्तः यः धातुः तदवयवस्य बशः इत्येव अन्वयः उचितः इत्यतः आह एकाचो धातोः इत्यादि। नाम अत्र या समस्या जायमाना वर्तते सा समस्या यदा प्रकटयिष्यते तदा इतोपि अत्र अस्माकं नाम किम् अत्र ग्रन्थकारः वक्तुम् इच्छन्नस्ति इत्यस्य विषयस्य स्पष्टता भविष्यति। किमुक्तं मूले पश्यन्तु, एकाचो धातोः इत्यादि। मूले पश्यन्तु, एकाचो धातोः नाम एकाच् यः वर्तते धातुः तस्य इत्येवं यदि सामानाधिकरण्येन अन्वयं कुर्मः अथवा सम्बन्धं स्थापयामः कयोः, धातोः इति पदे एकाचः इत्यस्मिन् पदे च अन्वये तु इह न स्यात्। तदा तु इह न स्यात्। किं न स्यात्? बश् एकाचो बश् भष् भावः न स्यात्। क्व नाम इह न स्यात्। इह नाम क्व, किं तत् स्थानम् इति तद्द्रष्टव्यं वर्तते। किं गर्दभयति इति समीचीनम्। अत्र गर्दभयति इत्यस्मात् अस्माभिः अग्रे प्रक्रिया साधनीया वर्तते। अत्र अन्ये नाम यः पक्षः उपस्थापितः वर्तते तस्य पक्षस्य अत्र स्पष्टता कर्तव्या वर्तते। नाम आक्षेपः सम्यक्तया आदौ अवगन्तव्यः। एकाच् यः धातुः तस्मात् अथवा तदेव तस्य
एवम् अर्थकरणे धातोः अवयवः यः एकाच् झषन्तः तस्य एवं च अर्थकरणे अस्ति कश्चन भेदः। सः भेदः एव अत्र सूक्ष्मतया ग्राह्यः वर्तते। तत्र च वैयधिकरण्येन धातोः एकाचः इत्यनयोः सम्बन्धस्थापनेन यः सूत्रार्थः लभ्यते सः एव कुतः, का इष्टता अथवा का अनिष्टता इति एवम् अग्रिमपाठे वयं विचारयिष्यामः। अद्यतनपाठे तावत् एतावन्तः एव विचाराः अत्र क्रियन्ते। अद्यतनपाठमत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।